हरिः ओम्। ॐ गणनां त्वा गणपतिगुं हवामहे कविं कवीनाम् मुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणस्पतानः शृण्वन्नोतिभिः सेदसाधनम् रणो देवी सरस्वती वाचेभिर्वाचिनीवते तेनामभित्रयवतु गणेशाय नमः सरस्वत्यै नमः श्रीगुरुभ्यो नमः हरिः ओम्। सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वं नारायणं देवमक्षरं परमं पदं विश्वतः परमान्नित्यं विश्वं नारायणगं हरिं विश्वमेवेदं पुरुषत्तद्विश्वोपजीवते अधिं विश्वस्यात्मेश्वरगं शाश्वतगं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरं ब्रह्म तत्त्वं नारायणः परः नारायणपरो ध्याताध्यानं नारायणः परः यश्च किञ्चित् जगत्सर्वं दृश्यते श्रूयतेऽभिवा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं कविगुं समुद्रेऽन्तं विश्वशम्भुवं पद्मघोषप्रतीकाशकं हृदयं चाप्यथामघम् अधो निश्चाविदस्यान्तेनाभ्यामुपरि तिष्ठते ज्वालमालाकुलं भाति विश्वस्यायतनं महत् सन्ततगुं शिलाभिस्थलं भक्त्याघोषसन्निभम् अस्यान्ते सुशिरगुं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितम् तस्य मध्ये महानग्निर्विश्वार्चिर्विश्वतोमुखः स्वग्रभग्वचन् तिष्ठन्नाहारमजरः कविः हिर्यगोर्धमदश्यायीरश्मयस्तस्य सन्तता सन्धावयति स्वं देहमापादतलमस्तकः तस्य मध्ये मण्डिशिखाणीयोर्ध्वा व्यवस्थितः नीलतो यदमध्यस्था विद्धुल्लेखे भवाश्वरः देवारशूकवत्तन्वे भीताभा आस्वत्यणोपमा तस्याः शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्म स शिव स हरिसेन्द्र सोऽक्षरः परमश्वराढ ऋतगुं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेधं विरूपाक्षं विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुप्रचोदयात्। ॐ सहस्रशीर्षा पुरुषः सहस्राच्च सहस्रपात् स भूमिं विश्वतो वृत्वा अद्य तिष्ठद्दशाङ्गुलम् पुरुष ये वेदगुं सर्वं यद्भूतं यच्च भव्यम् उदामृतत्वस्येषानः यदन्नेनाधिरोहति एतावाणस्य महिमा यतोऽध्यायागुश्च पुरुषः आदोऽस्य विश्वभूतानि त्रिपादस्यामृतं दिवे त्रिपादोऽर्थोदयेत् पुरुषः आदोऽस्य हेयाद्भवात् पुनः ततो विश्वं वह्रामद आशनानशने अभि तस्मात् विराडजायत विराजो अधिपूरुषः सजातो अत्यहिश्चथ पश्चात् भूमिमधो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वदः वसन्तो अस्यासीदाद्यम् ग्रेष्मयद्मः सरद्दविः तप्तास्यासन् परितयः त्रिसब्धः समिदः कृताः
देवायत्यग्यन्तन्वानाः अभद्नन् पुरुषं वशुं तं यज्ञं बर्हिषे प्रोक्षन् पुरुषं जातमकृतः तेन देवायजन्त साध्याऋषयश्च ये तस्मादिज्ञात् सर्वविदः संवृतं प्रषदाध्यम् अशोकस्तागश्चक्रवायव्यान् आरण्यान् ग्राम्यांश्च ये तस्मादिज्ञात् सर्वविदः संवृतं प्रषदाध्यम् अशोकस्तागश्चक्रे वायव्यान् आरण्यान् ग्राम्यांश्च ये तस्मादिज्ञात् सर्वविदः ऋचः सामानि सग्धिरे छन्दागुंसि सग्धुरे तस्माद् यशस्तस्मानजायत तस्मादश्वा अजायन्त ये केचो भयादतः गावो हजग्धुरे तस्माज्जाता अजावयः यत्पुरुषं जततुः अधिदाप्यकल्पयन् मुखं किमस्य कौ बाहु काभूरूपादा उच्छयते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः ऊरू तदस्य हत्वैश्च पभ्यागुं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादेन्द्रस्याग्निश्च प्राणाद्वायुरजायत नाभ्यामासिदन्तरिक्षं शेष्णोऽध्यौ समवर्तत अभ्यां भूमिर्दिशस्तोत्रात् तथा लोकागुं न कल्पयन् एदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदनि यदास्ते दाता पुरस्तात्यमुदा जहार शक्रप्रविद्वान् प्रतिशश्चतस्रजः तमेवं विद्वान् नमृत इह भवते अन्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् एहनागं महिमानस्य सन्ते यत्र पूर्वे साध्या सन्ति देवाः अभ्यः सम्भूत पृथिव्यैरसाच्च विश्वकर्मणस्तमवर्तसादि तस्य त्वष्टा विसुतद्रूपमेधे तत्पुरुषस्य विश्वमाचारमुग्धे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वान् नमृत इह भवते नान्यः पन्था विद्यते नाय प्रजापतिश्चर्तिगर्भेऽन्तः अजायमानो बहुधा विजायते तस्य देहा परिजानन्ति योऽन्म् अनेर्तेनां पदमिच्छन्ति वेदसा यो देवेभ्यः तपति यो देवानां पुरोहितः ऊर्वो यो देवेभ्यो जातः नमो ऋषाय ब्राह्मये ऋषं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वसे ह्रीश्चते लक्ष्मीश्च पत्न्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्याख्यम् इष्टं मनिषाणाम् मनिषाणां सर्वं मनिषाणां तच्छय्योरावृणीमहे दातुं यज्ञाय दातुं यज्ञपते दैवीहेर्स्वस्तिरस्तुनः तस्य सुमानुषेभ्यः ऊर्ध्वं दिगादिवेदनम् अन्तदुष्पते ॐ शान्ति शान्ति शान्तिः सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति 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 श्रीगुरुभ्यो नमः हरिः ओम् गणनायकं गणेश्वरं गणनायकं गणेश्वरं गणनायकं गणेश्वरं गणनायकं गणेश्वरं मूषिकवाहन श्रीगणनाथं गौरी तनयं
బాలగోపాల జయ బాలగోపాల బాలగోపాల జయ బాలగోపాల
साईं राम बोलो जय जय साईं राम। ईश्वर साई बाला अब आओ साई नंदलाला। आना ही पड़ेगा बाबा, आना ही पड़ेगा, आना ही पड़ेगा बाबा, आना ही पड़ेगा। भक्तों ने है आज पुकारा, हमने पुकारा बाबा, सबने पुकारा। दे दो हमको सहारा, आना ही पड़ेगा बाबा, आना ही पड़ेगा। शिरडी से आओ चाहे परती से आओ, मथुरा से आओ या अयोध्या से आओ, मक्का से आओ या मदीना से आओ, मक्का से आओ या मदीना से आओ। ओ मेरे मौला, ओ मेरे साई, तुम कहीं से भी आओ। ओ मेरे मौला, ओ मेरे साई, तुम कहीं से भी आओ। ओ मेरे साई, तुम कहीं से भी आओ। आना ही पड़ेगा बाबा, आना ही पड़ेगा, बाबा आना ही पड़ेगा। भक्तों ने है आज पुकारा, हमने पुकारा बाबा, सबने पुकारा। दे दो हमको सहारा, आना ही पड़ेगा बाबा, आना ही पड़ेगा, आना ही पड़ेगा। शिरडी से आओ चाहे परती से आओ, मथुरा से आओ या अयोध्या से आओ, मक्का से आओ या मदीना से आओ। ओ मेरे भोला, ओ मेरे साईं, तुम कहीं से भी आओ। आना ही पड़ेगा बाबा, आना ही पड़ेगा। मनवा बोलो जय सीताराम बोलो जय राम। मनवा बोलो जय सीताराम बोलो जय राधे श्याम। मनवा बोलो जय सीताराम बोलो जय राम। मनवा बोलो जय सीताराम बोलो जय राधे श्याम। सीताराम बोलो जय राधे श्याम। जय सीताराम बोलो जय राधे श्याम। सीताराम बोलो जय राधे श्याम। जय सीताराम बोलो जय राधे श्याम।
సమస్తలోకా సుఖినో భవంతు సమస్తలోకా సుఖినో భవంతు సమస్తలోకా సుఖినో భవంతు ఓం శాంతి శాంతి शांति। जय बोलो भगवान श्री सत्य साई बाबा जी की।